पिप्पलादर्शिकृत शनिस्तोत्रम् य पुरा नष्टराज्याय नलाय प्रददौ किल स्वप्ने तस्मै निज राज्यं स मे सौरिः प्रसीदतु केशनीलाञ्जनप्रख्यं मनच्चेष्टा प्रसारिणं छायामार्तण्डसम्भूतं नमस्यामि शनैश्वरम् नमोऽर्कपुत्राय शनैश्वराय निहारवर्णाजनमेचकाय श्रुत्वा रहस्यं भवकामदच्च फलप्रदो मे भव सूर्यपुत्रम् नमोस्तु प्रेतराजाय कृष्णदेहाय वै नमः शनैश्वराय ते तद्व शुद्धबुद्धिप्रदायिने यः एभिर्नामभिः स्तौति तस्य तुष्टो ददात्यसौ तदीयन्तु भयं तस्य स्वप्नेऽपि न भविष्यति पूर्णस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रान्तको यमः सौरिः शनैश्वरो मन्दः प्रियतां मे ग्रहोत्तमः नमोस्तु कोणसंस्थाय पिङ्गलाय नमोस्तुते नमस्ते बभ्रुरूपाय कृष्णाय च नमोस्तुते नमोस्ते रौद्रदेहाय नमस्ते बालकाय च नमस्ते यज्ञसज्ञाय नमस्ते सौरये विभो नमस्ते मंदसज्ञाय शनैश्वर नमोस्तुते प्रसादं कुरु देवेश दीनस्य प्रणतस्य च इति श्री पिप्पलाद ऋषिकृत शनिस्तोत्रम् श्री शनैश्वरार्पणमस्तु।